हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 41 श्लोका 8. अहो कुमारः अहो कुमारः अहो कुमारः मयि दग्धदृष्टिः मयि दग्धदृष्टिः मयि दग्धदृष्टिः. अहो कुमारो मयि दग्धदृष्टिः अहो कुमारो मयि दग्धदृष्टिः अहो कुमारो मयि दग्धदृष्टिः. स्मितं कृतं मां प्रति स्मितं कृतं मां प्रति स्मितं कृतं मां प्रति वत्सकेन वत्सकेन वत्सकेन. स्मितं कृतं मां प्रति वत्सकेन स्मितं कृतं मां प्रति वत्सकेन स्मितं कृतं मां प्रति वत्सकेन. अहो कुमारो मयि दग्धदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन. अहो कुमारो मयि दग्धदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन. अहो कुमारो मयि दग्धदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन. एहि एहि माम् इति एहि एहि माम् इति एह्येहि मामिति एह्येहि मामिति एह्येहि मामिति उपसार्य पाणी उपसार्य पाणी उपसार्य पाणी. एह्येहि मामित्युपसार्य पाणी एह्येहि मामित्युपसार्य पाणी एह्येहि मामित्युपसार्य पाणी. त्वयीश त्वयि ईश त्वयीश त्वयीश किं किं न कृतं वधूभिः किं किं न कृतं वधूभिः किं किं न कृतं वधूभिः. त्वयीश किं किं न कृतं वधूभिः त्वयीश किं किं न कृतं वधूभिः त्वयीश किं किं न कृतं वधूभिः. एह्येहि मामित्युपसार्य पाणी त्वयीश किं किं न कृतं वधूभिः एह्येहि मामित्युपसार्य पाणी त्वयीश किं किं न कृतं वधूभिः एह्येहि मामित्युपसार्य पाणी त्वयीश किं किं न कृतं वधूभिः. अहो कुमारो मयि दग्धदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन. एह्येहि मामित्युपसार्य पाणी त्वयीश किं किं न कृतं वधूभिः. अहो कुमारो मयि दग्धदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन. एह्येहि मामित्युपसार्य पाणी त्वयीश किं किं न कृतं वधूभिः. अहो कुमारो मयि दग्धदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन. एह्येहि मामित्युपसार्य पाणी त्वयीश किं किं न कृतं वधूभिः. अहो कुमारो मयि दग्धदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन. एह्येहि मामित्युपसार्य पाणी त्वयीश किं किं न कृतं वधूभिः. अहो कुमारो मयि दग्धदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन. एह्येहि मामित्युपसार्य पाणी त्वयीश किं किं न कृतं वधूभिः.
अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन ये ह्येहि मामित्युपसार्य पाणी त्वयीश किं न कृतं वधूभिः।